श्री दुर्गायै नमः। हर प्राणी अपने जीवन में चतुर्विध पुरुषार्थ यथा धर्म, अर्थ, काम और मोक्ष की कामना करता है। विशेषकर सुख, शांति और भय मुक्ति हेतु श्री दुर्गा माता के इन 32 नामों के स्तोत्र के नित्य पाठ अथवा श्रवण मात्र से प्राणियों के सभी इच्छित कार्य सिद्ध हो जाते हैं। अथ श्री दुर्गा द्वात्रिंशन्नामावली। दुर्गा दुर्गार्ते शमने, दुर्गा पद्विनिवारिणे, दुर्गमच्छेदिनी, दुर्गसाधिनी, दुर्गनाशिनी, दुर्गतोद्धारिणे, दुर्गनिहन्त्रे, दुर्गमापहा, दुर्गमज्ञानदा, दुर्गदैत्यलोकदवानला, दुर्गमा दुर्गमालोका, दुर्गमात्मस्वरूपिणी, दुर्गमार्गप्रदा, दुर्गमवेद्या, दुर्गमाश्रिता, दुर्गमज्ञानसंस्थाना, दुर्गमध्यानभासिनी, दुर्गमोहा, दुर्गमगा, दुर्गमार्थस्वरूपिणी, दुर्गमासुरसंहन्त्रे, दुर्गमायुधधारिणे, दुर्गमाङ्गी, दुर्गमता, दुर्गम्या, दुर्गमेश्वरी, दुर्गभीमा, दुर्गवामा, दुर्गवा, दुर्गधारिणे। नामावलीमिमां यस्तु दुर्गाया सुदे मानवः पठेत् सर्वभयान्मुक्तो भविष्यति न संशय। शत्रुभिः पीड्यमानो वा दुर्गबन्धगतोऽपि वा द्वात्रिंशन्नाम पाठेन मुच्यते नात्र संशय। इति श्रीदुर्गा द्वात्रिंशन्नामावली।